कारणेशवरमौलिकोटिपरिकल्प्यमानपदपीठिकाम् कालकालपणिपाशबाणदनुरङ्कुशामरुणमेकराम् कालभूतिलकलोचनां मनसि भावयामि परदेवताम् नद्रदीं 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 गन्धसारगनसारचारुनवनागवल्लिरसवासिनी सान्द्यरागमधुराधराभरणसुन्दराननशुचे स्मिताम् मन्दरायतविलोचनाममलबालचन्द्रकृतशेखरीम् इन्दिरारमणसोदरीं मनसि भावयामि परदेवताम् स्मेरचारुमुखमण्डलां विमलगण्डलं विमणिमण्डलां हारदामपरिशोभमानकुचभारभीरुतनुमध्यमां वीरगर्वहरनूपुरां विविधकारणेशवरपीठिकां हारवैरिसहचारिणी मनसि भावयामि परदेवताम् भूवलयपीठिकां वारिराशिमणिमेखलावलय वह्निमण्डलशरीरिणी वारिसारवह कुण्डलां गगनशेखरीं च परमात्मिका चारुचन्द्ररविलोचनां मनसि भावयामि परदेवताम् परदेवतां नद्रदीं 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 कुण्डलत्रिविधकोणमण्डलविहार षड्दलसमुल्लसत् पुण्डरीकमुखभेदिनीं च प्रचण्डभानुभासमोज्ज्वला मण्डलेन्दुपरिवाहितामृततरङ्गिणीमरुणरूपिणी मण्डलान्तमणिदीपिकां मनसि भावयामि परदेवताम् परदेवताम् वारणाननमयूरवाहमुखदाहवारणपयोदरां चारणादिसुरसुन्दरी चिकुरशेखरी कृतपदाम्बुजां कारणाधिपतिपञ्चकप्रकृतिकारणप्रथममातृकां वारणान्तमुखपारणां मनसि भावयामि परदेवताम् पद्मकान्तिपदपाणिपल्लवपयोधरानन सरोरुहां पद्मरागमणिमेखलावलयनिविशोभितनितम्बिनीं पद्मसम्भव सदाशिवान्तमय पञ्चरत्नपदपीठिकां पद्मिनीं प्रणवरूपिणीं मनसि भावयामि परदेवताम् परदेवतां नद्रदीं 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 आगमप्रणवपीठिकां
कुन्तलान्तगनभृङ्गमङ्गलविराजिनीं चूलिका शिखरमालिका वलय मल्लिका सुरभिसौरभां मालिका मधुरगण्डमण्डलमनोहरानन सरोरुहां कालिकामखिलनायिका मनसि भावयामि परदेवतां नित्यमेव नियमेन जल्पितां मुक्तिफलदामभीष्टदां शङ्करेण रचितां सदा जपेन्नामरत्ननवरत्नमालिकां जगत्यां जगत्यां जगत् जगदिति जगत् तेन त्यक्तेन त्यक्तेन भुञ्जीतास्त्यक्तेन तेन त्यक्तेन भुञ्जीताः त्यक्तेन भुञ्जीतास्त्यक्तेन भुञ्जीता मामा भुञ्जीतास्त्यक्तेन भुञ्जीता भुञ्जीता मा घृतो मा भुञ्जीता मा घृतः मा घृतो मा घृतः कस्य घृतो मा घृतः कस्य घृतो घृतः कस्य स्वित् कस्य घृतो घृतः कस्य स्वित् कस्य स्वित्तनं धनगुं स्वित् कस्य स्विद्धनं धनगुं स्विद्धनं धनमिति धनम् यस्मिन् सर्वाणि भूतान्यात्मैव भूद्विजानतः तत्र को मोहः शोक एकत्वमनुपश्यतः यस्मिन् सर्वाणि यस्मिन् सर्वाणि भूतानि सर्वाणि यस्मिन् सर्वाणि भूतानि सर्वाणि भूतान्यात्मा भूतानि सर्वाणि भूतान्यात्मा भूतान्यात्मा भूतान्यात्मैव आत्मा भूतान्यात्मैव आत्मैवैवात्मात्मैव भूतभूदेवात्मात्मैव भूत एवा भूदेवैव भूद्विजानतो भूदेवैव भूद्विजानतः अभूद्विजानतो अभूत् भूद्विजानतः विजानत इति व्यजानतः
तत्र कस्तत्र तत्र को मोहो मोहः कस्तत्र तत्र को मोहः को मोहो मोहः को मोहः को मोहः को मोहकः मोहः को मोहो मोहः कशोक शोक को मोहो मोहः कशोकः कशोक शोक कशोक एकत्वम् एकत्वग्शोक कशोक एकत्वम् शोक एकत्वमेकत्वग्शोक शोक एकत्वमनुपश्यतो अनुपश्यत एकत्वग्शोक शोक एकत्वमनुपश्यतः एकत्वमनुपश्यतो अनुपश्यत एकत्वमेकत्वम् अनुपश्यतः एकत्वमित्येकत्वम् अनुपश्यत इत्यनु अपश्यतः मनसि भावयामि परदेवताम् गन्धसारगनसारचारुनवनागवल्लिरसवासिनी सान्द्यरागमधुराधराभरणसुन्दराननशुचिस्मिताम् मन्दरायत विलोचनाममलबालचन्द्रकृतशेखरी इन्दिरारमण सोदरी मनसि भावयामि परदेवताम् स्मेरचारुमुखमण्डलां विमलगण्डलं विमणिमण्डलां हारदाम परिशोभमानकुचभारभीरुतनुमध्यमां वीरगर्वहरनूपुरां विविधकारणेशवरपीठिकां मारवैरिसहचारिणी मनसि भावयामि परदेवताम् भूवलयपीठिकां वारिराशिमणिमेखलावलय वह्निमण्डलशरीरिणी वारिसारवह कुण्डलां गगनशेखरीं च परमात्मिका चारुचन्द्ररविलोचनां मनसि भावयामि परदेवताम् कोणमण्डलविहार षड्दलसमुल्लसत् पुण्डरीकमुखवेदिनी च प्रचण्डभानुभासमोज्ज्वला मण्डलेन्दुपरिवाहितामृततरङ्गिणी मरुणरूपिणी मण्डलान्तमणिदीपिका मनसि
कारणप्रथममातृकाम् वारणान्तमुखपारणं मनसि भावयामि परदेवताम् पाणिपल्लवपयोधरानन सरोरुहाम् पद्मरागमणिमेखलावलयनी विशोभितनितम्बिनीम् पद्मसम्भव सदा शिवान्तमय पञ्चरत्नपदपीठिकाम् पद्मिनीं प्रणवरूपिणीं मनसि भावयामि परदेवताम् मङ्गलशरीरिणीम् आगमावयवशोभिनीमखिल वेदसारकृतशेखरीम् मूलमन्त्रमुखमण्डलां मुदितनादबिन्दुनवयौवनां मातृकां त्रिपुरसुन्दरीं मनसि भावयामि परदेवताम् कुन्तलान्तगणभृङ्गमङ्गलविराजिनीं चूलिकाशिखरमालिकावलय मल्लिकासुरभिसौरभां मालिका मधुरगण्डमण्डलमनोहरानन सरोरुहां कालिकामखिलनायिका मनसि भावयामि परदेवताम् नित्यमेव नियमेन जल्पितां मुक्तिफलदामभीष्टदां शङ्करेण रचितां सदा जपेत् नामरत्ननवरत्नमालिकाम् ईशावास्यमिदगुं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीता मा कृतः कस्य स्विद्धनम् ईशावास्यमीशोषावास्यमिदं वास्यमिदं वास्यमिदगुं सर्वगुं सर्वमिदं वास्यमिदगुं सर्वम् इदगुं सर्वगुं सर्वमिदं सर्वं यद्यत् सर्वमिदं इदगुं सर्वं यत् सर्वं यद्यत् सर्वगुं सर्वं यत्किं किं यत् सर्वगुं सर्वं यत्किं किं यद्यत् किं च किं यद्यत् किं च किं च किं च जगत्यां च किं च जगत्यां च जगत्यां च जगत्यां जगत्यां च जगत्यां जगत् जगत्यां जगत् जगदिति जगत् तेन त्यक्तेन भुञ्जीतास्त्यक्तेन तेन त्यक्तेन भुञ्जीताः त्यक्तेन भुञ्जीतास्त्यक्तेन भुञ्जीता मा भुञ्जीतास्त्यक्तेन भुञ्जीता मा भुञ्जीता मा घृतो मा भुञ्जीता मा घृतः
मामा घृतो घृतो मामा घृत कस्य घृतो मामा घृत कस्य कस्य घृतो घृत कस्य स्वित् कस्य घृतो घृत कस्य स्वित् कस्य स्वित् धनं धनगुं स्वित् कस्य स्वित् धनं धनगुं स्वित् धनं धनमिति धनम् यस्मिन् सर्वाणि भूतान्यात्मैव भूद्विजानतः तत्र को मोहः कः शोक एकत्वमनुपश्यतः यस्मिन् सर्वाणि सर्वाणि भूतानि सर्वाणि यस्मिन् सर्वाणि भूतानि सर्वाणि भूतान्यात्मात्मा भूतानि सर्वाणि भूतान्यात्मा भूतान्यात्मा भूतान्यात्मैव आत्मा भूतान्यात्मैव आत्मैवैवात्मात्मैव भूतभूदेवात्मात्मैव भूत भूदेवैव भूद्विजानतो भूदेवैव भूद्विजानतः अभूद्विजानतो अभूत् भूद्विजानतः विजानत इति व्यजानतः तत्र कस्तत्र को मोहः कस्तत्र को मोहः को मोहः को मोहकः मोहः को मोह कशोक को मोह कशोकः कशोक एकत्वम् कशोक एकत्वम् शोक एकत्वमेकत्वशोक एकत्वमनुपश्यतो अनुपश्यत एकत्वशोक एकत्वमनुपश्यतः एकत्वमनुपश्यतो अनुपश्यत एकत्वमेकत्वम् अनुपश्यतः एकत्वमित्येकत्वम् अनुपश्यत इत्यनु अपश्यतः पुण्डरीकमुखवेदिनी च प्रचण्डभानुभासमोज्ज्वला मण्डलेन्दुपरिवाहितामृततरङ्गिणी मरुणरूपिणी मण्डलान्तमणिदीपिका मनसि भावयामि परदेवताम् वारणमयूरवाहमुखदाहवारणपयोदरां चारणादिसुरसुन्दरी चिकुरशेखरी कृतपदाम्बुजां कारणाधिपतिपञ्चकप्रकृतिकारणप्रथममातृकां वारणान्तमुखपारणं मनसि भावयामि परदेवताम्
पाणि पल्लव पयोधरानन सरोरुहाम् पद्मरागमणि मेखला वलयनी विशोभितनितम्बिनीम् पद्मसम्भव सदा शिवान्तमय पञ्चरत्न पदपीठिकाम् पद्मिनीं प्रणवरूपिणीं मनसि भावयामि परदेवताम् आगम प्रणव पीठिकामलवर्णमङ्गलशरीरिणीम् आगमावयवशोभिनीमखिल वेदसारकृतशेखरीम् मूलमन्त्रमुखमण्डलां मुदितनादबिन्दुनवयौवनां मातृकां त्रिपुरसुन्दरीं मनसि भावयामि परदेवताम् कालिकातिमिरकुन्तलान्तगणभृङ्गमङ्गलविराजिनीं चूलिका शिखर मालिका वलय मल्लिका सुरभिसौरभां मालिकाम